ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। सर्वेषां जनानां सहकुटुम्बानां क्षेमस्थैर्यवीर्यविजयाैरारोग्य ऐश्वर्याणामभिवृद्ध्यर्थं वाराही प्रसादसिद्धिद्वारा समस्तशत्रुबाधा निवारणार्थं यथाशक्ति वाराही मूलमन्त्रजपम् अद्य करिष्ये। अस्य श्री वाराही मूलमन्त्रमहामन्त्रस्य दूर्वास ऋषिः, अनुष्टुप् छन्दः, श्रीवाराही मुद्रारूपिणी देवता, हुं बीजम्, रं शक्तिः, क्लीं कीलकम्। मम सर्वशत्रुक्षयार्थं श्रीवाराही मूलमन्त्रजपम् अद्य करिष्ये। ध्यानम्। उग्ररूपां महादेवीं शत्रुनाशनतत्परां क्रूरां वाराहीं वन्दे, मम सर्वकार्याणि सिद्धये। लं पृथिव्यात्मिकायै गन्धं समर्पयामि। हं आकाशात्मिकायै पुष्पाणि समर्पयामि। यं वायवात्मिकायै धूपमाघ्रापयामि। रम् अग्न्यात्मिकायै दीपं दर्शयामि। वम् अमृतात्मिकायै अमृतं महानैवेद्यं निवेदयामि। संसर्वात्मिकायै ताम्बूलादि सर्व उपचारान् समर्पयामि। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळि वार्ताळि वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगति जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम्। ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळि वार्ताळि वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगति जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम्। ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळि वार्ताळि वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगति जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम्। ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळि वार्ताळि वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगति जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम्। ऐं ग्लौं ऐं टह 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 टह। हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः। जम्भे जम्भिनी नमः। मोहे मोहिनी नमः। स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगतिजिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः। जम्भे जम्भिनी नमः। मोहे मोहिनी नमः। स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगतिजिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः। जम्भे जम्भिनी नमः। मोहे मोहिनी नमः। स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगतिजिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः। जम्भे जम्भिनी नमः। मोहे मोहिनी नमः। स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगतिजिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः। जम्भे जम्भिनी नमः। मोहे मोहिनी नमः। स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगतिजिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः। जम्भे जम्भिनी नमः। मोहे मोहिनी नमः। स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगतिजिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः। रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं। ॐ नमो भगवती वार्ताळी वार्ताळी वाराही वाराही वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां। सर्वेषां सर्व वाक् चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्व वाक् चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्व वाक् चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्व वाक् चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखी वराहमुखी अन्धे अन्धिनी नमः, रुन्धे रुन्धिनी नमः, जम्भे जम्भिनी नमः, मोहे मोहिनी नमः, स्तम्भे स्तम्भिनी नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्व वाक् चित्त चक्षुर्मुख गति जिह्वा स्तम्भनं कुरु गुरु शीघ्रं वश्यम् ऐं ग्लौं ऐं टह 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 हुं फट् स्वाहा। लं पृथिव्यात्मिकायै गन्धं समर्पयामि। हं आकाशात्मिकायै पुष्पाणि समर्पयामि। यं वायवात्मिकायै धूपमाघ्रापयामि। रम् अग्न्यात्मिकायै दीपं दर्शयामि। वम् अमृतात्मिकायै अमृतं महानैवेद्यं निवेदयामि। संसर्वात्मिकायै ताम्बूलादि सर्व उपचारान् समर्पयामि। ஆஸ்ட்ரோவேத் ஜோதிட வலையொலியின் இந்த பதிவை கேட்டதற்கு அனைவருக்கும் நன்றி.